श्रीगुरुभ्यो नमः। अथ श्रीमन्नारायणीयं चतुष्सप्ततितमं दशकं मथुरापुरीप्रवेशवर्णनम्। सम्प्राप्तो मधुरां दिनार्धविगमे तत्रान्तरस्मिन् वसन् आरामे विहिताशनः सखिजनैर्यातः पुरीमीक्षितुं प्रापो राजपथं चिरश्रुतिधृतव्यालोककौतूहल श्रीपुंसोद्यत कन्यपुण्यनिगलैराकृष्यमाणो नु किम् त्वत्पादाद्युतिवत्सरागशुभगास्त्वन्मूर्तिवद्योषितः सम्प्राप्ता विलसत्पयोधररुचो लोलाभवद्दृष्टिवत् हारिण्यस्त्वदुरस्थलीवदयिते मन्दस्मितप्रौढिवत् नैर्मल्योल्लसिताः कचौघरुचिवद् राजत्कलापाश्रिताः तासामाकलयन्न पाङ्गवलनैर्मोदं व्यालोलेषु जनेषु तत्र रजकं कञ्चित्पटी प्रार्थयन् कस्ते दास्यति राजकीयवसनै याहीति तेनोदितः सद्यस्तस्य करेण शेषमहृथा सोऽप्यापपुण्याङ्गतिं भूयो वायकमेकमायतमिमतिं तोषेण वेषोचितं दाश्वांसं स्वपदन्निनेथ सुकृतं को वेद जीवात्मनाम् मालाभिस्तवकैस्तवैरपि पुनर्मालाकृता मानितः भक्तिं तेन वृतान् लक्ष्मीं च लक्ष्मीपते कुब्जामब्जविलोचनां पति दृष्ट्वाङ्गरागे तया दत्ते साधु किलाङ्गराग मददास्तस्या महान्तन् हृदि चित्तस्था मृजुतामथ प्रतयितुं गात्रेऽपि तस्या स्फुटं गृह्णन् मञ्जुकरेण तामुदनयस्तावज्जगत्सुन्दरीं तावन्निश्चितवैभवास्तव विभो नात्यन्तपापा जनाः यत्किञ्चित् ददते स्म शक्त्यनुगुणं ताम्बूलमाल्यादिकं गृह्णानः कुसुमादिकिञ्चन तदा मार्गे निबद्धाञ्जलिः नातिष्ठं बतः यतोऽद्य विपुलाम् आतिर्व्रजामि प्रभो एष्यामीति विमुक्तयापि भगवन्नाले पदात्रयात्तया दूरात् कातरया निरीक्षितगतिस्त्वं प्रादिशो गोपुरम् आघोषानुमिदत्वदागम स्महा हर्षोल्लसद्देवकी वक्षोजप्रगलत्पयोरसमि समिषात्वत्कीर्तिरन्तर्गता आविष्टो नगरीं महोत्सववतीं कोदण्डशाला व्रजन् माधुर्येण नु पुरुषैर्दूरेण दत्तान्तरः सद्भिर्भूषितमर्चितौ वरधनुर्मामेति वादात् पुरः प्रागृह्णाः समरोपय किल समा क्राक्षीरमा भाङ्क्षीरपि श्वः कंसक्षपणोत्सवस्य पुरतः प्रारम्भ तूर्योपमः चापध्वंसमहाध्वनिस्तव विभो देवानरोमाञ्चयत् कंसस्यापि च वेपतुस्तदुदितः कोदण्डखण्डध्वयी चण्डाभ्याहतरक्षिपूरुषरवैरुत्फूलितो भूत्वया शिष्टैर्दुष्टजनैश्च दृष्टमहिमा प्रीत्या च भीत्या ततः सम्पश्यन् पुरसम्पदं प्रविचरन् सायं गतो वाटिकाम् श्रीदाम्ना सह राधिका विरजहं खेदौ
वदन् प्रस्वपन् आनन्दन्नवतारकार्यघटनाद्वातेश संरक्ष माम् इति श्रीमन्नारायणीये भगवतो न मथुरापुरी प्रवेशवर्णनं नाम चतुःसप्ततितमं दशकं समाप्तं। नारायणाखिलगुरो भगवन्नमस्ते। नारायणाखिलगुरो भगवन्नमस्ते। अथ पञ्चसप्ततितमं दशकं कंसवधवर्णनं। प्रातः सन्त्रस्तभोज क्षितिपतिवचसा प्रस्तुते मल्लतूर्ये सङ्गे राज्ञा च नभिययुषि गते नन्द गोपेऽपि हर्म्यम् कंसे सौधाधिरूढे त्वमपि सह बलः सानुगश्चारुवेशः रङ्गद्वारगतो कुपितकुवलया पीडनागावलीडम् पापिष्ठापेहि मार्गधृतमिति वचसा निष्ठुरक्रुद्धबुद्धेः अम्बष्टस्य प्रणोतादधिकजवशुषा हस्तिना गृह्यमाणः केलिमुक्तोऽथ गोपीकुचकलशचिरस्पर्धिनं कुम्भमस्य व्याहत्यालीयता स्वं चरणभुवि पुनर्निर्गतो वल्गुहासी हस्तप्राप्योऽप्यगर्म्यो झटिति मुनिजनस्येव धावन् गजेन्द्रं क्रीडन्नापत्य भूमौ पुनरभिपततस्तस्य दन्तं सजीवं मूलादुन्मूल्य तन्मूलगमः गमहितमहामौक्तिकान्यात्ममित्रे प्रातस्त्वं हारमेभिर्ललितविरचितं राधिकायै दिशेति गृह्णानन्दन्तमंसे युथमतहलिना रङ्गमङ्गाविशन्तं त्वां मङ्गल्याङ्गं भङ्गीर वसहृतमनोलोचना वीक्ष्य लोकाः हंहोदन्यो हि नन्दो नहि पशुपालाङ्गनानो यशोदा नोदन्येक्षणा स्त्रिजगति वयमेवेति सर्वे शंसुः पूर्णः ब्रह्मैव साक्षात् निरवधि परमानन्द सान्द्रप्रकाशं गोपेषु त्वं व्यालसेन खलु तावदावेदितो भूः दृष्ट्वा तत्त्वां तदेदं प्रथममुपगते पुण्यकाले जनौघाः पूर्णानन्दा विपापाः सरसमभिजगो स्मृतानि चाणूरो मल्लवीरस्तदनु नृपगिरा मुष्टिको मुष्टिशाली त्वां रामं चाभिभेदे झटिति विमिथो मुष्टिपातातिरूक्षम् उत्पातापातनाकर्षण विविधरणान् यासतां तत्र चित्रम् मृत्योः प्रागेव मल्ल प्रभुरगमदयं भूरिशो बन्धमोक्षान् हार्दिकष्टं कुमारौ सुललितवपुषौ मल्लवीरो कठोरौ न द्रक्ष्यामो व्रजामस्त्वरितमिति जने भाषमाणे तदानीं चाणूरन्तं करोद्ब्राह्मण विगलदसुं पोतयामासितोर्व्यां पिष्टो भून्मुष्टिकोऽपि धृतमत हरिणा नष्टशिष्टैर्ददावे कंसः संवार्यतूर्यं खलमतिरविदन् मार्यान् पितृंस्तान् आहन्तो व्याप्तमूर्तेस्तव च समशिषदूरमुत्सारणाय हृष्टो दुष्टोक्तिभिस्त्वं गरुड इव गिरिं मञ्चन्नुदञ्चत् खड्गौ व्यावल्गदुस्सग्रहमपि च हठात् प्राग्रहीरौग्रसेनं सद्यो निष्पिष्टसन्धिं भुवि नरपतिमापत्
मापात्य तस्योपरिष्टात् त्वय्यापात्ये तदैव त्वदुपरि पतिता नाकिनां पुष्पवृष्टिकी किं किं ब्रूमस्तदानीं सततमपि भिया त्वद्गतात्मा स बेजे सायुज्यं त्वद् त्वद्वदोत्था परमपरमितौ वासनाकालनेमे तद्भ्रातॄनष्टपिष्ट्वा द्रुतमतपितरो सन्नमन्नुग्रसेनं कृत्वा राजानमुच्चैर्यदुकुलमखिलं मोदयन् कामदानैः भक्तानामुत्तमञ्चोद्धव मञ्चोद्धवममर गुरोराप्तनीतिं सखायं लब्ध्वा तुष्टो नगर्यां पवनपुरपतेरुन्दिमे सर्वरोगान् इति श्रीमन्नारायणीये कंसवधवर्णनं नाम पञ्चसप्ततितमं दशकं समाप्तं। नारायणाखिलगुरो भगवन्नमस्ते। नारायणाखिलगुरो भगवन्नमस्ते। अथ षट्सप्ततितमं दशकम् उद्धवदूतवर्णनम्। गत्वा मात्रेरहोभिः सर्वज्ञस्त्वं सह मुसलिना सर्वविद्यां गृहीत्वा पुत्रन्नष्टय्यमनिलयना नादाहृतं दक्षिणार्थं दत्त्वा तस्मै निजपुरमगानन् पाञ्चजन्यं स्मृत्वा स्मृत्वा पशुपसुदृश प्रेम भारप्रणुन्नाः कारुण्येन त्वमपि विवशः प्राहिणोरुद्धवन्तं किञ्चामुष्मै परमसुहृदे भक्तवर्याय तासां भक्त्युद्रेकं सकलभुवने दुर्लभं दर्शयिष्यन् त्वन्माहात्म्यप्रतिमपि पिशूनं गोकुलं प्राप्य सायं त्वद्वातार्भिर्बहुश रमयामास नन्दै यशोदां प्रातर्दृष्ट्वा मणिमयरथं शङ्किता पङ्कजाक्षः श्रुत्वा प्राप्तं भवदनुचरन् त्यक्तकार्याः समीयुः दृष्ट्वा चैनं त्वदुपमलसद्वेषभूषाभिरामं स्मृत्वा स्मृत्वा तव विलसितान् युच्चकैस्तानि तानि रुद्धालापा कथमपि पुनर्गद्गदा वाचमूचुः सौजन्यादीन् निजपरविदामप्यलं विस्मरन्त्यः श्रीमन् किं त्वं पितृजनकृत प्रेषितो निर्दयेन क्वासौ कान्तानगरसुदृशां हा हरे दातपायाः आश्लेषाणाममृतवपुषो हन्त मे चुम्बनानाम् उन्मादानां कुहकवचसां विस्मरेत् कान्तकावा रासक्रीडा लुलितललितौ विश्ले विश्लतत्केशपाशं मन्दोद्भिन्न श्रमजलकणौ लोभनीयन् त्वदङ्गं कारुण्याब्धे सकृदपि लिङ्गितुं दर्शयेति प्रेमोन्मादात् भुवनमदन त्वत्प्रियास्त्वां विलेपुः एवं प्रायैर्विवश वचनैराकुला गोपिकास्ताः तत्सन्देशो प्रकृतिमनयत्सोत विज्ञानगर्भैः भूयस्ताभिर्मुदितमतिभिस्त्वन्मयि भिर्वधूभिः तत्तद्वार्ता सरसमनयत् कानिचिद्वा सराणि त्वत्प्रेरोद्गानैः सहितमनिशं सर्वतो गेहुकृत्यं त्वद्वार्तैव प्रसरति मिथस्यैव चोत्स्वापलापाः चेष्टाः प्रायस्त्वदनुकृतयस्त्वन्मयं सर्वमेवं दृष्ट्वा तत्र व्यमुहदधिकौ विस्मयादुद्धवोऽयं राधाया मे प्रियतममिदं मत्प्रियैवं ब्रवीति त्वं किं मौनं कलयसि सखे मानिनी मत्प्रियेव
इत्याद्येव प्रवदति सखी त्वत्प्रियो निर्जयेन माम् इत्थं रमयदयन् पलाक्षीम् एष्यामिद्राग्नुपगमनं केवलं कार्यभारात् विश्लेषेऽपि स्मरणदृढता सम्भवान् मास्तु खेदः ब्रह्मानन्दे मिलति न चिरात् सङ्गमो वा वियोगः तुल्यो वा स्यादिति तव गिरा शोकरोन्निर्व्यथास्थाः एवं भक्तिः सकलभुवने नेक्षिता न श्रुता वा किं शास्त्रौघे किमिह तपसा गोपिकाभ्योत् नमोऽस्तु इत्यानन्दाकुलमुपगतं गोकुलादुद्धवन्तं दृष्ट्वा दृष्टो पुरपते पाहि मामामयोगात् इति श्रीमन्नारायणीये उद्धवदूत्यवर्णनं नाम षट्सप्ततितमं दशकं समाप्तं। नारायणाखिलगुरो भगवन्नमस्ते। नारायणाखिलगुरो भगवन्नमस्ते। अथ सप्तसप्ततितमं दशकम् जरासन्धादियुद्धवर्णनञ्च सैरन्द्यास्तदनुचिरं स्मरातुरायाः यातो भूः सुललितमुद्धवेन सार्धम् आवासं त्वदुपगमोत्सवं सदैव ध्यायन्त्या प्रतिदिनवास सज्जिकायाः उपगते त्वयि पूर्णमनोरथां प्रमदसम्भ्रमकं प्रपयोधरां विविधमाननमाददतीं मुदा रहसितां रमयाञ्च कृशे सुखं पृष्टां वरुं पुनरसो आवृणोद्वारकी भूयस्त्वया सुरतमेव निशान्तरेषु सायुज्यमस्त्विति वदेदबुध एव कामं सामीप्यमस्त्वनिशिमित्यपि नाब्रवीत् किम् ततो भवान् देवनिशासु कासुचित् मृगीदृशं तां निभृतं विनोदयन् अदादुपश्लोक इति श्रुतं सुतं स नारदात् सावत तन्त्रविद् बभौ अक्रूरमन्दिरमितोत्त बलोद्धवाभ्याम् अभ्यर्चितो बहुनुतो मुदितेन तेन एवं विसृज्य विपिनागत पाण्डवेय वृत्तं विवेदित तथा धृतराष्ट्रचेष्टाम् विगाता जामातो परमसुहृदो भोजनृपतेः जरासन्धेरुन्धत्यन वधिरुषान्देत मथुराम् रथाध्यैर्जोलब्धैः कतिपयबलस्त्वं बलयुतः त्रयोविंशत्यक्षौहिणी तदुपनीतं समृत्ताः बद्धं बलात् बलेन बलोत्तरं त्वं भूयो बलोद्यमरसेन मुमोच्चितैनं निःशेषदिग्जय समाहृत विश्वसैन्यात् कोऽन्यस्ततो हि बलपौरुषवास्तदानीं भग्नः सलग्नहृदयोऽपि नृपैः प्रणुन्नः युद्धं त्वया व्यधित षोडशकृत्त एवम् अक्षौहिणीश्शिव शिवास्य जगन्त विष्णु सम्भूय सैकनवति त्रिशतं तदानीम् अष्टादशेस्य समरे समुपेयुषि त्वं दृष्ट्वा पुरोतव यवनं त्रिकोट्या त्वष्ट्राविधाप्य पुरमाशु पयोधि मध्ये तत्रातयोगबलतः स्वजनाननैषीः पद्म्यां त्वं पदममाली चकित इव पुरान् निर्गतो धावमानः
म्लेच्छेशेनानुयातो वद सुकृतविहीनेन शैलेन्यलैषीः सुप्तेनान्द्र्याहतेन द्रुतमतमुचुकुन्देन भस्मीकृतेऽस्मिन् भूपायास्मै गृहान्ते सुललितवपुषा तस्तिषे भक्तिवाजे ऐक्ष्वाकोहौ विरक्तोऽस्म्यखिल नृपसखे त्वत्प्रसादैककाङ्क्षी आदेवेति स्तुवन्तौ वरविततिषुं तन्निःस्पृहौ वीक्ष्य हृष्यन् मुक्ते मुक्ते तुल्य मुक्ते तुल्याञ्च भक्तिं सकलमलां मोक्षमप्याशु दत्त्वा कार्यं हिंसा विशुद्ध्यै तप इव च सत्तदा प्रार्थ लोकप्रतीत्यै तदनु तदनु मथुरां गत्वा हत्वा चमू यवनाहृतां मगधपतिना मार्गे सैन्ये पुरैव निवारितः चरमविजयं दर्पयास्मै प्रदाय पलायितः जलधिनगरीयातो वातालयेश्वर पाहि माम् इति श्रीमन्नारायणीये जरासन्धादियुद्धवर्णनं नाम सप्ततितमं दशकं समाप्तं। नारायणाखिलगुरो भगवन्नमस्ते। नारायणाखिलगुरो भगवन्नमस्ते।